त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदां शृण्वन्नो महानीराजं दर्शयामि समस्तोपचारान् समर्पयामि श्रीगुरुभ्यो नमः हरिः ओम्। ओम प्रातरग्निं प्रातरिन्द्रकं हवामहे प्रातर्मित्रावरुणाः प्रातरश्विनाः प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातस्योमुद्रकं हुवेम प्रातर्जितं भगमुद्रकं हुवेम वयं पुत्रमदिते योविधत्ता आद्रस्यत्यं मन्यमानस्तुरश्चिते राजादित्यं भगं भक्षीत्याः वनप्रणेतर्भगसत्यराजः भगेमान्द्रियमुदवदतन्नः भगप्रणोदनेकोभिरश्वैः भगप्रणपन्नपन्तस्याम उदेदाणे भगवन्तस्याम उत प्रविद्य उत मध्ये अह्नाः उतोदितामघवन् सोमिजस्य वयं देवानागं सपतौ स्याम भगयेव भगवानुमस्तु देवाः तेन वयं भगवन्तस्याम तन्त्वा भगसर्वविद्यो हवीमि तनो भगपुरये भवेह समद्धरा योषसो नमन्त तथित्रावे वसुषके पदाय सर्वासीनं वशकितं वदन्नः रथमिवाश्वावाजिनः वहन्तो यूयं पातसुस्तभ्यस्तदानः यो माहात्म्ये भागिनं संसमनाभागन्दिते अभागमग्नेयं कुरु मामध्ये भागिनं कुरु भाग्यदेवतायै नमः शन्नो मित्रशं नमः शन्नो भवत्तर्यमा शन्नो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि सतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतो तद्वक्तारमवतो अवतु माम् अवतु वक्तारम् ॐ शान्तिः शान्तिः शन्नो मित्रशं वरुणः शन्नो भवत्तर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामादीते तद्वक्तारमादीते आदीर्मां शान्तिः ॐ शान्तिः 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 सहनाववतो सहनौ भुनक्तो सह वीर्यं करवावहै तेजस्विनावधीतमस्तमाविद्विषावहैः ॐ शान्तिः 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 नमो वाचे यादो तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः शुभ्यो मन्त्रशुभ्यो मन्त्रपतिभ्यो मामांशयो मन्त्रशुभो मन्त्रपतिः मन्त्रशुभो मन्त्रपतिं परातां वैश्वदेवें वाचमद्याशकं शिवामदस्थां जुष्टाहं देवेभ्यः सर्वमेद्यावश्यकं विश्वमिदं जगत् सर्वतन्त्रस्तूर्यस्य धर्म ब्रह्म प्रजापति भूतं वदिष्ये भवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा उपत्रणो वत्तरणं मे प्रजायै विषोणां भूयातो वत्तरणमहं प्रजायै विषोणां भूयातं प्राणापानो मृत्योर्मापानं प्राणापानो मामाहावृद्धम् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यां मधुमनिष्यां मधुमदीं देवेभ्यः वानुद्यागं स्तोषेण्याहं मनुष्येभ्यः तम्मा देवाः अवन्तिशोभायै पितरो नमन्तु ॐ शान्तिः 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 अच्छञ्जोरावणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवीः पुत्रस्नः स्वस्तिर्मानुषेभ्यः ॐ स्वस्तिदादिभेदं शन्नो अस्तद्विपदेः सन्ततिष्पदे ॐ शान्तिः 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 अवतारिते गोमतो अभेत्तिदादिसिद्धर्थं पूजोत्तरेरते सर्वज्ञस्वयत्वं गणाधिपतये नमः महागणपतये नमः नीराञ्जनं दर्शयामि नमस्ते समर्पयामि गजानन महाराज की जय। ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरप्रभुजनमय समाय स्वाहा। ओम श्रीं गणपतये वरवरप्रभुजनमय समाय स्वाहा। ओम श्रीं ह्रीं सर्वज्ञस्वयस्मै गणाधिपतये नमः महागणपतये नमः प्रार्थनाः समर्पयामि। ओम गणपतये नमः ओम अंबिकासूनवे नमः ओम विघ्नेशाय नमः ओम जगन्नाथाय नमः ओम विनायकाय नमः ओम शंभुपुत्राय नमः ओम स्कंदपूर्वजाय नमः ओम एकदंताय नमः ओम शूर्पकर्णाय नमः ओम हेमांगाय नमः
सर्वभूषणाय नमः ओम सर्वज्ञाववेदनाय नमः ओम विकटाय नमः ओम सर्वमेकलाय नमः ओम लंबोदराय नमः ओम महाकायाय नमः ओम बलुनाय नमः ओम मूषकवाहनाय नमः ओम वाचांशवाय नमः ओम कपिलाय नमः चालचंद्राय नमः अंगुरप्रभवे नमः गजकर्णकाय नमः विशालाक्षाय नमः विघ्नराजाय नमः सुप्रियाय नमः गुरवे नमः कुमार गुरवे नमः हेरंभाय नमः जगन्नाय नमः चतुर्भुजाय नमः ब्रह्मचारिणे नमः ब्रह्मरूपाय नमः गुरुमते नमः वरदाय नमः अम्बा पूजिताय नमः धूमकेतुदाय नमः धूमकेतवे नमः प्रसन्नास्याय नमः हरिश्चन्द्रवरप्रदाय नमः विदुषे नमः विराजमानाय नमः विद्याधरपूजिताय नमः घन्याय नमः मोदकासनाय नमः सर्वकार्याग्रहभूताय नमः ताम्रजन्नाय नमः देवाय नमः चित्राभरणभूषिताय नमः सर्वसिद्धिकराय नमः सर्वलोकपूज्याय नमः गणाग्रजाय नमः द्वैमातराय नमः जनधराय नमः सर्वदेवा ग्रहपूजिताय नमः मुञ्जीपतये नमः वक्रतुण्डाय नमः सर्वदेवमयाय नमः यम्ने नमः सर्वविद्याधिपाय नमः अध्यात्रे नमः देवभावसपूजिताय नमः स्थूलखण्डाय नमः स्थूलभुजाय नमः स्थूलसूक्ष्मसपूजिताय नमः शिवाय नमः परशुहस्ताय नमः सर्वज्ञाय नमः शंकरप्रियाय नमः गल्लब्धवरदाय नमः सुपुष्काय नमः रामपूजिताय नमः भक्तप्रियाय नमः महारूपाय नमः दमयन्तीवरप्रदाय नमः कामांगनाशनाय नमः विष्णवे नमः भगीरथसपूजिताय नमः दिव्यरूपधराय नमः श्रीमते नमः परमात्मने नमः क्षरन्दरसंस्थाय नमः पर्वतसंकाशाय नमः गुणश्रेष्ठकृपानिधये नमः गजरूपाय नमः भगवते नमः विजयिने नमः कृष्णपूजिताय नमः शक्तिधराय नमः मातृकामण्डलाचित्राय नमः त्रिकोणोद्यानाय नमः दुन्दिलाय नमः प्रधानपुरुषाय नमः जञ्जाय नमः परब्रह्मणे नमः सनातनाय नमः नक्षत्रमालाभरणाय नमः अनन्ताय नमः रमाप्रियाय नमः गौरीपुत्राय नमः ईश्वरसंवे नमः योगदेवपुत्रंस्ताय नमः महागणपतये नमः अष्टोत्तरशतनामाक्षराणि समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः नागाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः पालचन्द्राय नमः गजाननाय नमः प्रचण्डाय नमः शूर्पकर्णाय नमः हेरम्भाय नमः स्कन्दपूर्वजाय नमः सिद्धिमहागणपतये नमः षोडशमहागणपतये नमः षोडशनामाव्याख्यानं समर्पयामि योपां पुष्पं वेदाक्षवान् प्रजावाहनं क्षमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावाहनं क्षमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति यो वेदादौश्वरप्रोक्त वेदान्ते प्रतिष्ठितः तस्य प्रहृतिलीलस्य परस्य महेश्वरः मङ्गलमूर्ते विघ्नहरादिविघ्ननाशना कृपाकरा विघ्नेश्वराय नमः वेदोक्तं दुष्पाञ्जलिमभीष्टप्रार्थनाः समर्पयामि देवदेवोत्तमाय देवता सर्वमाय अखिलाण्डकोटिब्रह्माण्डनायकाय महागणपतये नमः चतुर्वेदप्रिया चतुर्वेदपधारयाम् अग्निमीहीने पुरोहितं यज्ञस्य देवतिजं होदाहं हरिः ओं शेत्वोर्जेत्वा वायुवस्थेवो सविताः प्रात्परितश्रेष्ठतमाय कर्मणे ज्ञायाहि वीतये नृणानो हव्यदादगे होदास्परिशेषन्नो देवीः अभिष्टयापभवन्तु वीतयेः संयोरभिश्रावन्तनः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीन्मनीषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु तथास्तु सर्वे जनाः सुखिनो भवन्तु तथास्तु समस्तसन्मङ्गलानि सन्तु तथास्तु उत्तरोत्तराभिवृद्धिरस्तु तथास्तु सत्यायेताः आशिषः सन्तु तथास्तु सर्वं श्रीमहागणपति पादारविन्दार्पणमस्तु महागणपतये नमः चित्रशामरादि सत्रमप्यामि कामं भेजामि वाद्यं वशामि गीतं श्रावयामि अक्षरारोप्यामि रथारोप्यामि गगनारोप्यामि नमस्कारोपचार देवोपचार भक्तोपचार शुद्धोपचार शुद्धोपचार षोडशोपचार पूजा समर्पयामि कायेन वाचा सेन्द्रियाभ्यात्मनावाप्य स्वभावादन् करोमि यद्यत् रस्मै श्रीमन्नारायणाय समर्पयामि अनया पूजया महागणपतिप्रीतिदानो तत्सद्ब्रह्मार्पणमस्तु कृष्णार्पणमस्तु ओम नमो गणपतये नमो गणपतये नमः ब्रह्मपतये नमः सर्वमंगलप्राप्त्यर्थम् उत्तरनीराञ्जनं दर्शयामि आचमनीयं समर्पयामि दिग्रक्षां धारयामि मध्यमिदं वादेन सहनेन रक्षा गजानन महाराज की